वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ पार्वती परमेश्वरौ। अद्य यावत् अस्माभिः द्वितीयसर्गस्य कथा दृष्टा यत् राजा दिलीपः तथा धेनुः वनं गतवन्तौ। तदनन्तरं राजा दिलीपः जानाति यत् अधुना एषा धेनुः वर्तते सा रक्षिता वर्तते, कोऽपि तस्याः उपरि आक्रमणं न करिष्यति इति सः चिन्तयति। तत् विचिन्त्य सः किञ्चित् कालपर्यन्तम् अद्रेः सौन्दर्यं, हिमालयस्य सौन्दर्यं पश्यति। यदा सः तत् पश्यन् आसीत् तस्मिन्नेव समये एकः सिंहः गाम् आकर्षति तथा गुहायां च नयति। तस्याः आक्रन्दनं श्रुत्वा राजा दिलीपः जानाति यत् केनचित् तस्याः धेनुः उपरि आक्रमणं कृतम् इति कृत्वा सः पश्यति कुत्र अस्ति सा इति कृत्वा। तद् दृश्यम् इत्यादिकं दृश्यते यत् सिंहः साक्षात् तस्याः उपरि आक्रमणं कृतवान्, तस्याः उपरि स्थितः वर्तते। तदा एव तुनीरात् सः शरं निष्कासयितुं प्रयतते, किन्तु तत्र सः प्यारलैज्ड् भवति। he cannot remove that arrow and he cannot shoot. That time what happens, up to this we had seen. Let me show next shloka. Idam drishyam vartate, pashyantu. He tries to remove an arrow. In this picture they have actually he has removed that arrow, but he cannot. But that is just picture, so let's move. Then what happens? Let's see. बाहुप्रतिष्ठम्ब विवृद्धमन्युः अभ्यर्णमागस्कृतमस्पृशद्भिः राजा स्वतेजोभिरदैह्यतान्तर्भोगीव मन्त्रोषधिरुद्धवीर्यः। अयं श्लोकः अन्वयं पश्यामः साक्षात्। बाहु प्रतिभ विवृद्धमन्युः, तस्याः बाहुः नाम हस्तः प्रतिभ जातः, पैरालाइज जातः। तस्मात् कारणात् विवृद्धमन्युः, यस्य मन्युः नाम क्रोधः विवृद्धः तादृशः राजा दिलीपः। बाहु प्रतिभ विवृद्धमन्यु राजा दिलीपः मंत्रौषधिरुद्धवीर्यः भोगी इव। भोगी नाम सर्प। कीदृशः अभवत् अथवा कीदृशः अदैह्यत्? मंत्रौषधिरुद्धवीर्यः भोगी इव, यथा सर्पः। कीदृशः सर्पः? मंत्रैः अथवा औषधैः यस्य बलं संरुद्धम् अस्ति, तद्वत् अयं राजा इति। भोगी इव अभ्यर्णम् आगस्कृतम् अस्पृशद्भिः स्वतेजोभिः अभिरन्तः अदह्यत इति अर्थः। तस्य वस्तुतः एकमेकं पदं पश्यामः, तदनन्तरम् आङ्ग्लम् अपि वदिष्यामि। बाहुप्रतिष्ठम्भ विवृद्धमन्युः, संजीवनी टीकायाम् एवं वर्तते। बाहुप्रतिष्ठम्भ इत्यस्य अर्थः बाहोः प्रतिष्ठम्भनम् अथवा प्रतिष्ठम्भेन। प्रतिष्ठम्भ नाम किं? प्रतिबन्धेन अथवा प्रतिबन्धे सति। बाहोः प्रतिबन्धे सति, when that hand was paralyzed, तस्मात् कारणात् विवृद्धमन्युः प्रवृद्धशेषः अथवा प्रवृद्धकोपः, प्रवृद्धक्रोधः सः राजा। अग्रिमं पदम् अस्ति मंत्रोषधिरुद्धवीर्यः। मंत्र औषधिभ्यां, मंत्रेण तथा औषधिना यस्य वीर्यः, यस्य बलः
रुद्धः जातः सः प्रतिबद्धशक्तिः। तद्वत् सर्पः इव अथवा भोगी इव, भोगी इत्यस्य कृते अपरः शब्दः प्रदीयते। भोगी राजभुजङ्गयोः, भोगी इत्यस्य भुजङ्ग इति अर्थः तु भवति राजा इत्यपि भवति इति शाश्वतकोशे तत्र वर्णनं लभते। अभ्यरणं नाम अन्तिकम्, अन्तिकम् उपकण्ठ अन्तिक अभ्यर्ण अभ्यग्र अपि अभितः इति अव्ययं वर्तते। अमरकोशे अस्य प्रतिपादनम् अस्ति एव। अभ्यरणम् इत्यस्य नाम किम्? अन्तिकम्। इतोपि समानार्थिनः शब्दाः प्रदीयन्ते। आगस्कृतम् इति नूतनः शब्दः स्यात् भवतां कृते, मम कृते अपि। आगस्कृतम् इत्यस्य अर्थः भवति अपराधकारिणम्। आगस्कृतः इत्यस्य अपराधी, अपराधकर्ता इति अर्थः। आगस्कृतं तं सिंहम्, अपराधकारिणं तं सिंहम् अस्पृशद्भिः स्वतेजोभिः, with his tej, he cannot, even he is in front of Raja Dilipa, but Raja Dilipa cannot do anything to that Simha. That's how he is getting burned himself by his tejas. That's how Mallinatha explains, right? So Raja is feeling guilty in that sense, or feeling very angry. Correct. Because he can, even his enemy is in front of him, he cannot do. That's how he is feeling little bit angry on himself. Okay. Now we'll see the Raja means the king. Bahu Pratistambha Vivruddha Manyuhu means what? Whose Manyuhu means rage or anger has increased due to the paralyze, his hand. Mantraushadhi Ruddha Virya means what? Who was like a cobra, whose power or virya or balam has been restrained through aushadhi or mantra shakti, that kind of bhogi. Adahyata was burnt. Raja Dilipa was burnt. Through what? Swatve tejobhi, by his own energy, by his own tejaha. Any another word for teja? By his own vigor, he was burnt. Avagatam Mahoday, avagatam. That's how the shloka goes. Now next. अस्मिन् श्लोके समासः किञ्चित् विवृणोतु कृपया. बाहुः प्रतिष्ठम्भः षष्ठी. बाहु प्रतिष्ठम्भेन. तृतीया पुनः प्रतिष्ठम्भेन विवृद्धः मन्युः. विवृद्धः मन्युः, विवृद्धमन्युः इति एकपदं. केन इति चेत् प्रतिष्ठम्भेन इति तृतीया कुर्मः, अथवा पञ्चमी अपि कर्तुं शक्यते. प्रतिष्ठम्भात् कारणं प्रतिपाद्य तत्र पञ्चमी अपि कर्तुं शक्यते. तथैव प्रवृद्ध. अस्माकं पुस्तके बहवः एते बहूनि पदानि सन्ति, यत् तृतीया भवेत् वा पञ्चमी भवेत्. अस्माकं कोविद पुस्तके तस्मिन् यदा वयं मल्लिनाथं पश्यामः चेत् किञ्चित् भेदः भासते. कथं तत्र पुस्तके तस्मिन् न अयं श्लोकः तु पुस्तके नास्ति, परन्तु बहवः श्लोकाः सन्ति तस्मिन् मल्लिनाथेन तृतीया कृता, परन्तु अस्माकं पुस्तके पञ्चमी इति दत्तमस्ति. कर्तुं शक्यते खलु. करणम् इति कुर्मश्चेत् तृतीया, यदि तत्र कारणं निर्दिष्टव्यम् अथवा हेतुः यदि दातव्यः चेत् पञ्चमी कुर्मः. समासः बहुधा भवति खलु, कर्तुं शक्यते. तृतीया अस्माकं विवक्षायां कर्तुं शक्नुमः किम्? विवक्षा यथा अस्ति तथा कुर्मः. यदि तत्र हेतुः प्रतिपादनीयः चेत् पञ्चमी कुर्मः. यदि तत्र करणं दर्शनीयं, तत्र करणं किं नाम, तत्र पुनः केन विवृद्धः कोपः इति चेत् प्रतिष्ठम्भेन, बाहोः प्रतिष्ठम्भेन. अत्र तथैव प्रदत्तं खलु, बाहोः प्रतिष्ठम्भेन विवृद्धमन्युः इति प्रदत्तम्. तद्वद् मंत्रौषधिः रुद्धवीर्यः. मंत्रौषधिः रुद्धवीर्यः. मंत्रश्च औषधिश्च. तत्र तु सरलम् अस्ति. तत्तु
द्वन्द्वसमासः भवति। द्वन्द्वः। अन्यत्तु अन्यत्तु सरलं वर्तते, अस्पृशद्भिः नये। इतोपि किमपि पदं त्यक्तं वा? न, सरलम् एवं वर्तते। भुजस्तम्भेन तत्र प्रवृद्धक्रोधः दिलीपराजः अपराधकारिणां समीपे स्थितः अस्ति, किन्तु तं सिंहम् आगस्कृतम् इति किं पदं भवान्? आगस्कृतम् आगस्कृतम् इति अहं तदा पूर्वमेव उक्तवान्, मम कृते अपि नूतनम् अस्ति। तत् कथं निर्मितं तत्तु कथं वक्तुं शक्यते, इति उपसर्गपूर्वकम् आगस्। अहं वस्तुतः एतस्मिन् विषये पश्यामि प्रथमतः, तदनन्तरम् एव कमेण्ट् कर्तुं। मल्लिनाथस्य टीकायां नास्ति वा इति शब्दस्य प्रयोगः? न, एतत् सर्वं मल्लिनाथटीका खलु। तत्र सः किं प्रतिपादयति, प्रतिशब्दं ददाति तावदेव। आगस्कृतं नाम किम्? अपराधकारिणं। तद् आगस्कृतं रूपं कथं साधितं तस्य कृते अहं तु व्याकरणम् एव शरणं गच्छामि। आगस् इति शब्दस्य अपराधः इति अर्थः, आगः इत्यस्य। कृतः इत्यस्य अर्थः भवति आगः करोति इति आगस्कृतः। यः अपराधं करोति सः अपराधकर्ता इति अर्थः। आगः इत्यस्य अपराधः इति अर्थः लभते। तत्तु जातं खलु अधुना। आगः इत्यस्य अपराधः, विसर्गस्य पुरतः ककारः वर्तते इति कृत्वा विसर्गस्य ऋत्व, तत्र सकारस्य आगम सुडागम भवति वा? तत्र सुट् आगमः। संस्कृतम् इति पदमस्ति, तद्वदेव सुडागम भवति वा? न, तत्र सुडागमे तत्र किम् आवश्यकं भवति, सम्परिभ्याम् अथवा सम्पर्युपेभ्यः करोतौ भूषणे इति सूत्रं वर्तते। भूषणार्थे अस्ति वा करोति इति धातुः? अत्र तु भूषणार्थे नास्ति। भूषणार्थे नास्ति इति कृत्वा तत्र सुटागमः न भवति। न भवति चेत् इदं रूपं कथं साधितम् इति चेत्, आगः इति रूपम्, आगस् इति प्रातिपदिकं, ततः कृतम् इति प्रत्ययः योजितः, कृतप्रत्ययः योजितः इति कृत्वा आगस् इति यत् प्रातिपदिकम् अस्ति ततः कृतं वर्तते, तत्र किमपि न कर्तव्यं। यथा अस्ति तथा तत्र स्थापनीयम्, आगस् कृतं, तावदेव। यथा नमस्कारः नमस्करोति नमस्करोमि इति तद्वदेव भवति। आम् आम्। अस्तु महोदय, धन्यवादः। समीचीनम्। एवम् एतादृशाः प्रश्नाः भवन्ति चेत् उत्तमः, पृच्छन्तु यथावकाशं। यदि उत्तरं दातुं समर्थोऽस्मि चेत् वदामि, अन्यथा अहं दृष्ट्वा वदिष्यामि। साधु, निश्चयेन, चिन्ता मास्तु भवान्। तमार्यगृह्यं निगृतधेनुः मनुष्यवाचा मनुवंशकेतुं विस्माययन् विस्मितमात्मवृत्तौ सिंहोरुसत्वं निजगादसिंहः। तत्र भवन्तः अपि यदि श्लोक इत्यादिकं भवतः पुरतः वर्तते चेत् पश्यन्तु। कदाचित् अत्र यथा मया टाइप कृतं कुत्रचित् पदं त्यक्तं भवति, अनन्तरम् अहम् अवगच्छामि यद् अत्र किञ्चित् मिसिङ्ग् भवति चेत् वदन्तु, यत् किमपि दृश्यते चेत्। अन्वयं पश्यामः। तमार्यगृह्यं निगृहीतधेनुः सिंहः, गृह्यं मनुवंशकेतुं सिंहोरुसत्वं तं विस्मितं, पुनः अत्र टाइपो वर्तते, मकारः अत्र भवेत्, आत्मवृत्तौ मनुष्यवाचा विस्मापयन् अथवा विस्माययन् निजगाद। सरलं वाक्यम् एवं वर्तते, सिंहः मनुष्यवाचा दिलीपं निजगाद। He spoke to Dilip. That is the main sentence. But which kind of simha? Grihita dhenuhu, nigrihita dhenuhu, one who has attacked or who has captured that dhenuhu, that kind of simha. Nigrihita dhenuhu simha. Grihyam, grihyam ityasya krite tatra one who is very respected, that way we have to take.
गृह्यं मल्लिनाथ विल एक्सप्लेन रिगार्डिंग दिस। यः आर्यैः स्वाश्रयेण सेव्यते सः गृह्यः इति उच्यते। आर्य जनैः यः सेव्यते आदरपूर्वकं सः गृह्यः इति शास्त्रेषु प्रसिद्धः। इतोपि कीदृशः वर्तते सः? मनुवंशकेतुः अस्ति। कः? राजा दिलीपः। मनुवंशस्य केतुः ध्वजः अथवा उत्तमः पुरुषः इति अर्थः। इतोपि कीदृशः वर्तते? सिंहोरुसत्वं, one who is like a simha, lion. The तेज of Dilipa is compared with Simha's तेज. तं दिलीपं विस्मितं, विस्मितं किमर्थं विस्मितं? प्रथमतः he could not remove his arrow, he got paralyzed. That's how he was already, विस्मित, आश्चर्यचकितः संजातः आसीत्। पुनः एकवारम् आश्चर्यं, किम्? आत्मवृत्तौ मनुष्यवाचा विस्माययन् निजगाद। Whatever Simha wanted to say, he spoke through Manushявani. That's how Raja was double surprised. Now let's see. संजीवनी टीका। निगृहीता नाम पीडिता, आकर्षिता, आक्रमिता धेनुः येन सह। येन सह यथा पश्यामः अत्र ज्ञातुं शक्यते। कः समासः? तृतीया। निगृहीता पीडिता धेनुः येन सह निगृहीतधेनुः नाम सिंहः। गृह्यम्, अत्र गृह्यम् इत्यस्य अर्थः एवं प्रतिपाद्यते। आर्याणां सतां गृह्यं पक्षम्। पदास्यैः इव आह्यापक्षेषु च इति क्यप् प्रत्ययः विहितः, तेन गृह्य इति रूपं साधितम्। मनुवंशस्य केतुं नाम चिह्नं, केतुयातकं। तं केतुं नाम चिह्नं यः धरति मनुवंशस्य, सः मनुवंशकेतुं। सिंहः इव ऊरुसत्वम्, ऊरुसत्वम् इत्यस्य कः अर्थः? महाबलः। One whose balam is like simha, सिंहोरुसत्वम्। आत्मवृत्तौ इत्यस्य अर्थः आत्मनः वृत्तौ बाहुस्तंभकः व्यापारे अभूतपूर्व व्यापारात् विस्मितम्। अयं राजा दिलीपः पूर्वमेव विस्मितः आसीत्। कस्मात्? पूर्वव्यापारः जातः खलु। कः व्यापारः? His arrow was stuck and that never happened before. Only first time he's experiencing this kind of situation. So that's how he अभूतपूर्व व्यापारात् विस्मितः आसीत्। पुनः तत्र सिंहः किं वदति? मनुष्यवाचा, तं दिलीपं मनुष्यवाचा करणेन विस्माययन्। मनुष्यवाचा एव तत्र करणमस्ति अधुना। तया वाचया सः विस्माययन्, विस्मयनाथ प्रापयन् निजगाद इति उच्यते। स्मिङ् इत्यस्य अर्थः भवति ईषद् हसनं, किञ्चित् स्मैल् इति धातोरणिचि वृद्धौ अथवा अयादि आदेशे शत्रुप्रत्यये च सति विस्माययन् इति रूपं सिद्धं भवति। तत्र पाठभेदाः अपि एवं वदन्ति। विस्मापयन्, तत्र व्याकरणे एतस्मिन् विषये बहुवी चर्चा तत्र निजन्तप्रकरणे प्रचलति। यदा वयं पठन्तः स्मः तदा एतस्मिन् विषये किञ्चित् पठितम् आसीत्, अधुना न स्मर्यते। एतस्मिन् विषये असैन्मेण्ट्। आकारान्तात् धातवः सति पुगागं भवति इति निजन्ते तु अस्ति खलु। धापयति वा ध्यापयति दापयति, तत्रैव तत्र वर्णितं पश्यन्तु। विस्मापयन् इति पाठे पुक् आगमम् अत्र वक्तव्यं, पुगागमः तत्र उच्यते। किन्तु वस्तुतः विस्माययन् इति रूपं बहुवारं साधु इति ते चिन्तयन्ति। कथं तस्य कृते उच्यते? तच्च नित्यं स्मयतेः इति हेतुभयविवक्षायाम् एव इति भीष्मोर्हेतुभये इति आत्मनेपदं विस्मापयमान इति स्यात्। किन्तु अत्र तु प्रयोगः विस्माययन् इति अस्ति खलु।
विस्मापयन् इति भासते, किन्तु तथा नास्ति। रूपं करणीयं चेत् विस्मापयमान इति भवेत्, किन्तु तत्र पूर्णार्थं तत्र तु विस्मापयन् इति कुत्रचित् दृश्यते, किन्तु तद् न साधु। यतोहि आत्मनेपदत्वात् तत्र विस्मापयमान इति रूपं भवेत् इति कृत्वा किं रूपं साधु? विस्माययन् इति रूपं साधु। तदेव अग्रे दीयते। तस्मान् मनुष्यवाचा विस्माययन् इति रूपं सिद्धं, करणविवक्षायां न कश्चित् दोषः इति उच्यते। केतुः इत्यस्य ध्वजः इति अर्थः। पुनः एकवारम् अस्य अर्थं पश्यामः। सिंहः, द लायन, निगृहीतधेनुः, who has captured or who has attacked, who has seized that cow, that kind of simha. Nijagada, he spoke. What he spoke, we'll see that later. But Vismayayan nama, making him surprised, right? Vismayayan. Tam dilipam. निजंत प्रद दृश्यते महोदय। निजंत वर्तते, निजंत। विस्मायन, मेकिंग हिम आश्चर्यचकित, विस्मितं। तस्य कृते इतोपि आङ्ग्लशब्दाः सन्ति वा? अत्र किं प्रदत्तं वर्तते तद् द्रष्टव्यम्। स्पोकिंग एक्सेंट ऑफ हू, हाँ, astonishing him, thus astonishing him, already astonished. Okay, the person who was already vismita and again vismayayan, double he has doing, right? So that is how Manuvamshaketum, the most illustrious Ketu, Dhvajaha, the Raja was. That is how shloka goes. अधुना आर्य इति शब्दस्य व्याख्या प्रदीयते। कर्तव्यम् आचरन् कार्यम्, अकर्तव्यम् अनाचरन्, तिष्ठति प्रकृताचारे स आर्य इति स्मृतः। आर्य आर्य इति शब्दः बहुधा श्रूयते, किन्तु आर्यः कः? अकर्तव्यम् आचरन् कार्यम्, अकर्तव्यम् अनाचरन्। सरलं वर्तते तद्, भवान् तु अवगच्छति एव, न विवरणम्। अधुना किं वदति मनुष्यवाचा सः सिंहः? तस्य श्लोकः बहु साधु श्लोकः। अलम महीपाल तव श्रमेण। मम एक महोदय, पूर्वस्मिन् श्लोके ये समासान् सन्ति किञ्चित् विवक्षतु। निगृहीतधेनुः इत्यस्य अर्थः निगृहीताधेनु येन सह निगृहीतधेनु। अग्रिमः शब्दः वर्तते निगृहीतधेनुः सिंहः गृह्यं मनुवंशकेतुः। अत्र मनोः वंशः षष्ठी, मनोः वंशः मनुवंशः, मनुवंशस्य केतुः मनुवंशकेतुः, पुनः षष्ठी। ततः सिंहोरुसत्वं, सिंहस्य इव उरुसत्वं, कर्मधातुः। उरुसत्वः यस्य सः, तत्र किं कुर्मः? बहुव्रीहि कुर्मः, कर्मधारे प्लस बहुव्रीहि। सिंहः इव ऊरुसत्वः, सिंहोरुसत्वः यस्य सः राजा दिलीपः, तं राजानं तं सिंहोरुसत्वं सिंहः निजगाद। सिंहः सिंहोरुसत्वं निजगाद, तत्र पुनः अलङ्कारिका भाषा एषा। सिंहः सिंहोरुसत्वम् इति अस्ति। पुनः किम् अन्यत् पदम्? आत्मवृत्तौ, आत्मनः वृत्तिः आत्मवृत्तिः, तस्यां वृत्तौ आत्मवृत्तौ। एतदपि बहुव्रीहि भवति वा? आत्मनः वृत्तिः इति षष्ठी, तत्पुरुषः। आत्मनः वृत्तिः आत्मवृत्तिः, तस्याम् आत्मवृत्तौ इति अर्थः। मनुष्यवाचा तु सरलम्। मनुष्यस्य वाक् वाचा षष्ठी, षष्ठी तत्पुरुष। मनुष्यस्य वाक्, मनुष्यवाक्,
तस्य तृतीयां कुर्मश्चेत् मनुष्यवाचा। वाक् इति शब्दः, वाचा इति तृतीयान्तं रूपं। मनुष्यवाचा निजगात अब्रवीत् इति अर्थः। अन्यत्तु निजगाद इति तु लिट् जातम्। अग्रिमम् अलं महीपाल तव श्रमेण प्रयुक्तमप्यस्त्रमितो वृथा स्यात् न पादपोन्मूलनशक्तिरंहः शीलोच्चये मूर्च्छति मारुतस्य। सः प्रथममेव हे महीपाल अलं तव श्रमेण इति वदति। साधुश्लोकः, मह्यं बहु रोचते अयं। हे महीपाल, महीं पालयति इति महीपालः अथवा महीपः इति अपरः शब्दः। तव श्रमेण अलम्, अलम् इत्यर्थे तृतीया विभक्ति भवति। तत्र नियमाः सन्ति। कारकप्रकरणे कदाचित् अधीताः स्युः। अलं तव श्रमेण, हसनेन अलं, रोदनेन अलं, तद्वत् श्रमेण अलं। किमर्थम् एवम् उच्यते श्रमेण अलम् इति? इतः मयि प्रयुक्तमपि अस्त्रं वृथा स्यात्। वाट् एवर् यू try to throw or discharge against me, it is going to be vritha, useless. So don't put your efforts, enough efforts. Why? He gives the example. Simha is explaining, don't try to use or waste your time. He says padapon mulana shaktihi marutasya ramhah shilochaye na murchati. Means what? The Maruta, who has a lot of power, who can actually uproot the padapa, a big trees. That kind of power, that kind of what power? Another word, shakti. Shakti. अहम् आङ्ग्ल शब्दमपि इतोपि लभन्ते वा? That kind of strength that Vayu has, that air has, that fury of that storm can uproot any tree with his power, with his strength. But though he has that kind of strength, he cannot uproot the mountain. He cannot do anything to the mountain. In the similar way, even though you are a powerful person, you are strengthy, but you cannot do anything to me. That's how he wants to convey. So now let's see Mallinatha how he explains. हे महीपाल तव श्रमेण अलम्। बहु सरलं वाक्यम् इति कृत्वा तत्र किमपि न, किन्तु आशयः कः इति चेत् साध्य अभावात् श्रमः न कर्तव्यः। वाट् एवर् यू डू, यू आर नॉट गोइंग टू गेट युवर साध्य। वाट् इज युवर साध्य? You have to release that cow. That's how you are thinking, right? So I am not going to leave that cow. So don't put your efforts. That's it. अत्र गम्यमान साधन क्रियापेक्षया श्रमस्य करणात् तृतीया, तत्र तृतीया किमर्थं प्रयुक्ता? तस्य कृते अत्र प्रदीयते, कारणं प्रदीयते यत् यत्र कुत्रापि अलं शब्दस्य प्रयोगः तत्र करणार्थे तृतीया श्रमेण अलम् इति। उक्तं च न्यासाद्योत्ते न केवलं श्रूयमाना एव क्रिया निमित्तं करणभावस्य। एतस्मिन् विषये द्रष्टव्यम्। उक्तं च न्यासात् द्योत्ते न केवलं श्रूयमाना, अत्र न्यासम् इत्यादिकं न ज्ञायते मया। एतत् त्यजन्तु, अनन्तरं यदि समयः लभते चेत् अहं पश्यामि। अपि तर्हि गम्यमानापि इति अलं भूषणपर्याप्तिशक्तिवारणवाचकम्। अलम् इत्यस्य अलङ्करोति इत्यस्मिन् भूषणार्थे अलं प्रयोगः। पर्याप्त्यर्थम् अत्र तु पर्याप्त्यर्थम् अलं शब्दस्य प्रयोगः। अलं शब्दस्य बहवः अर्थाः भूषण, पर्याप्ति, शक्तिवारणवाचकं भवति। अत्र तु पर्याप्तिवाचकं भविष्यति। इतः नाम किम्? अस्मिन् मयि। इतः आफ्टर् अस्मिन् मयि, मम उपरि तत्र तसिल् प्रत्ययः अथवा तसि प्रत्ययः कृतः। तस्मात् सार्वविभक्तिकः तसि प्रत्ययः।
इति उच्यते। प्रयुक्तकम् अपि अस्त्रं वृथा स्यात्, even though you are trying to throw that astram, it is going to be vritha. That's why तथा हि पादपोन्मूलन शक्ति, पादपः उन्मूलने शक्ति यस्य तत् तथोक्तं मारुतस्य रंहः वेगः, the speed of मारुत, the fury of मारुत, शीलोच्चये नाम पर्वते न मूर्छति न प्रसरति इति सरलः अर्थः। अत्र किमपि वक्तव्यं वा पुनः? न महोदय, सरलमेव दृश्यते। महिपालः, महिं पाति इति महिपालः, तस्य सम्बुद्धौ हि महिपाल श्रमेण पादपोन्मूलन शक्ति। अत्र तु मल्ली टीकायां तु उक्तमेव। अधुना स्वस्य परिचयं सः कारयति, साधुश्लोकः अयमपि। कैलासगौरं वृषमारुरुक्षोः पादार्पणानुग्रहपूतपृष्ठम् अवेहि मां किङ्करमष्टमूर्तेः कुम्भोदरं नाम निकुम्भमित्रम् इति। कैलासगौरं वृषम् अथवा वृषभम् आरुरुक्षोः अष्टमूर्तेः पादार्पणानुग्रहपूतपृष्ठं निकुम्भमित्रं कुम्भोदरं नाम किङ्करं माम् अवेहि अवगच्छ जानीहि। किं जानीहि? किङ्करं जानीहि। कस्य किङ्करं? पुनः अष्टमूर्तेः इति कर्तुं शक्यते। किं नाम, किम् अभिधेयम्? उच्यते कुम्भोदरः इति मम नाम, कुम्भोदरं नाम माम् अवेहि जानीहि। कस्य मित्रं? निकुम्भमित्रं। पुनः कीदृशः अहमस्मि? पूतपृष्ठः अहमस्मि। केन? पूतपृष्ठः पादार्पणानुग्रह पूतपृष्ठः, यस्य पाद अर्पणेन अनुग्रहीतः पूतपृष्ठः यस्य वर्तते, किं बहुव्रीहिसमासः। पादार्पणानुग्रहपूतपृष्ठः यस्य सः वृषभः, अहं, सः अहं, सोऽहं। कस्य पादार्पणेन? कस्य पादार्पणम्? अष्टमूर्तेः पादार्पणेन अनुगृहीतपूतपृष्ठः यस्य सः। किन्तु किमर्थं तत्र पादं स्थापयितुं सः इच्छति? उच्यते वृषम् आरुरुक्षोः। क्षम्यतां, मया पादार्पणानुग्रहपूतपृष्ठ इत्यस्य वृषभ इति अर्थः कृतः, तथा न, सिंहः इति अर्थः। क्षम्यतां, सिंहस्य वर्णनम् अस्ति। कस्य उपरि सः आरुरुक्षुः वर्तते? भगवान् शिवः। उच्यते वृषम् आरुरुक्षुः सः वर्तते। तस्य आरुरुक्षोः अष्टमूर्तेः पादार्पणानुगृहीतपूतपृष्ठः सिंहः मम नाम कुम्भोदरः इति। कीदृशः वृषभः? उच्यते कैलासगौरः। कैलासवत् यः श्वेतवर्णीयः वर्तते तद्वत् शुभ्रः। मल्लिनाथः किं वदति? कैलासगौरं नाम किं? कैलासः इव गौरवः, कैलासः इव गौरः, कर्मधारय नाम शुभ्रः। नन्दिः, नन्दी कीदृशः वर्तते? शुभ्रः नन्दी वर्तते। चामीकरं च शुभ्रं च गौरम् आहुः मनीषिणः। चामीकरं च शुभ्रः, चामीकरं शुभ्रं गौरम् एते श्वेतार्थिनः शब्दाः इति मनीषिणः वदन्ति। चामीकरः अपि तथैव भवति। शुभ्रं गौरम् इति समानार्थिनः शब्दाः। गौरम् इत्यस्य कृते शुभ्रः प्रयोगः क्रियते। अस्तु इति शाश्वत। वृषम् इत्यस्य अर्थः क्रियते वृषभम्। आरुरुक्षोः तत्र सन्नन्त खलु, आरोढुम् इच्छोः, सन्नन्तं तु धातु भवति, रूह धातु। हाँ, रूह धातु, तस्य प्रथमं आंग उपसर्गेण सह रूह धातु वर्तते। ततः अयं प्रत्ययः आरोढुम् इच्छुः। करेक्ट। स्वस्य उपरि पदं निक्षिप्य वृषम् आरोहते। आरोहत इत्यर्थः, वन हू पुट्स हिज
put on the top of or on the, you know what, पीठ को क्या बोलते हैं, back, back. back on Simha, then he, you know, आरोहण, he does his आरोहणम on bull. अष्टौ मूर्तयः यस्य सः अष्टमूर्तिः, सः अष्टमूर्तिः, तस्य अष्टमूर्तेः शिवस्य। अष्टमूर्तयः अत्र प्रदीयन्ते, पृथिवी, सलीलं, तेजो, तेजः, वायुः, आकाशः, पंचदश, 1 2 3 4 5, सूर्य, चंद्रमस, 6 7, सोमयाजी। हाँ, अष्टमूर्तयः सन्ति, पृथिवी, सलीलं, तेजो, वायुराकाशमेव च, सूर्याचन्द्रमसौ, सोम याजिचेत्यष्टमूर्तयः। वस्तुतः सोमयाजितेष्टमूर्तयः इति एकनिमेषः एव अवशिष्टः। पादार्पणानुग्रहपूतपृष्ठं तस्य सिंहस्य किम् एड्जेक्टिव्, पादार्पणं पादन्यासः, तदेव अनुग्रहः, प्रसादः, तेन प्रसादेन पूतं पृष्ठं भवेत्, पृष्ठं जातम् अत्र, पृष्ठं यस्य तं तथोक्तं निकुम्भमित्रं। निकुम्भस्य, निकुम्भ इति कस्य नाम जानाति वा? अन्य कोऽपि गणः स्यात्, शिवगणः स्यात्। हाँ हाँ हाँ, तत्र वृषभस्य नाम निकुम्भ इति न लभते खलु, कदाचित् तस्य मित्रः स्यात् इति मन्ये। अहं न निकुम्भविषये किमपि न जानामि, निकुम्भस्य अयं मित्रः अस्ति तावदेव, निकुम्भमित्रं